ये पराशुभः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेदग्रहाभितो दिक्षुषिताः उतैनं गोपा अद्रिशरणुदार्यः सदृष्टो विनयाति नः नमोऽस्तु निग्रीप्रार्थाय मीरुके अथो ये अस्य सत्वानो हन्तेभ्यो तन्नमः प्रमुं च तन्वनस्तमुपयोर्याज्यामः याचते हतैकवः परादा भगवो भवति जन्नतनु कपतिनो विशल्यो मानवान् उत अनेसन्यसयानिकव आहुरख्यनिकङ्गतिः याते हेति विदुष्टवहते बभूवते धनुभूतयास्मानस्तय क्षमया परिभुजा परिते धन्वनो हेति तस्मान्विनतु विश्वता हतो ययि पुष्पवाये शिवो नः सुमना भव नमस्तायुधाय नाथकाय कृष्णवे उमाभ्यां मुदते नमो बाहुभ्यां तव दन्पने मानो महान्तमुतमानो अर्वकं मानो उषन्तमुतमानो उषितं मानो बलिः पितरं मातरं मानः प्रियास्तन्तो रुद्रवीरिकः मानस्तोखे तनये मान आयुषि मानो गोपुमानो अश्वे झुलीरिकः मानो वीरानुद्रभामिनो बहिरेह विघ्नन्तः सदमित्वा हवामहे ॐ नमः तीर्थानि प्रचरन्ति शिखाहस्तानि खङ्गिनः केकाकुंसहस्रयोजने बधन्वानि तन्वसे नमोऽस्तु रुद्रेभ्यो ये दिव्ये काम्बर्खमिकवः तेभ्यो दश प्राचे दश दक्षिणा दश प्रतेचे दशो देचे दशोद्धाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो निरयन्तु ते यन्तक्मो तस्थनो ज्येष्ठितमे खां जम्बे दद्मः ॐ नमः सम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पुष्णारुकमिव वन्दनं मृत्योर्मुक्षीयमामृतात् दूर्वशं भयं दूर्वामायेवानामसि पनितमगं सस्मितमं प्रवृतमं दुष्टतमं देवहूतमं ॐ चन्द्रमा मनसो जातचक्षोः सूर्यो अदायता श्रोत्रात् वायुश्च प्राणश्च मुखात् गतिरदायता